ओम नमो भगवते रुद्राय नमस्ते रुद्रमन्यमहावतो दशमिन्नमः नमस्ते आसुन्मने बाहुभ्यामुदते नमः या तेजश्रोतमहाशिवं बहुदे तनुहां शिवाय जरव्याय तवतया रुद्रमणयः याते रुद्रशिवः तनुरघोरा भावकाशने तयानस्तानमय शम्तामयागिरि शम्ताविजागजहे यामिषं गिरियं तास्ते विवर्यस्तवे शिवं गिरितारुमागहिंसे पुरुषं जगतः शिवेन वशदाद्वा गिरिशच्चावदाम संविधानः सर्वज्ञं सुमनासतः अत्यभोजित वक्ता प्रथमो देवाभ्युघैंगट सर्वाग्नवार्यम्बयन्तर्वार्याचदान्यः असुविस्त्राम आरोत पुष्मङ्गलः ये चेमागं रुद्रापितो दक्षः ऋतः सरदो वैशाखं येडयेमहे असव्यो वसर्पतिनीलग्रीवाविलोहितः उतैनं गोपा दुषन्नदृहार्यः उतैनं विश्वभूतानि सदृश्यमणयातिनः नमो अस्य नीलग्रीवाय सहस्राक्षारमीडुजे अतो ये अत्वतत्त्वानहं तेभ्यो अकरं नमः प्रमुच्चै वनस्तमुपयो नाट्योज्यहां जाटे अस्तशव परात भगवापः अवदस्वादनुस्सहं सहस्राशदोषधे निशीरशल्यानां गवो शिवो नस्समनो भवां विज्जं धनुकवर्धनावशल्यं बाणभोगमुतोः अनेशन्नदेशन्न आभूरशृङ्गिधे याते एड्मुष्टमयस्ते बहुते धनुः तयास्मान् विशस्तामशारोजः नमस्ते अस्वायदाय नृतदादुष्टमेः उपामुतातिनः बहव्यातवते तन्मने परिते तन्मने इति रस्मानुषुतः अतो स्तवारे अस्मृदेहितं नमस्ते अस्तु भगवान् श्रीश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाय रुद्राय श्रीनीलकण्ठाय मृत्युञ्जयाय सर्वेश्वरा सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे तेनान्यहे दिशान्यपते नमो नमो वृक्षेभ्यो ऋकेशेभ्यो पशूनां पते नमो नमः नमस्तिङ्गरादिशेमते पतेनां पते नमो नमो बुभुलुषानिव्याधिनाम् अव्याधिनां पते नमो नमो हरिकेशापवेदने पुष्टानां पते नमो नमो भवस्ते एतं दिगता पते नमो नमो रुद्रातापने क्षेत्राणां पते नमो सुन्तायन्ताय पवनां पते नमो नमो रोहिताय सपते वृक्षाणां पते नमो नमो अन्तरे वाणिजाय कक्षाणां पशुपते नमो नमो भुवन्ते वारिवस्कोषदीनां पते नमो नमो वृक्षे च रोषाय कान्दपते नमो नमो कृष्णवीताय दावते अत्वानां पते नमः ओम नमः समानाय निव्याधनाम् अव्याधनां पते नमो नमः कुकुमारशङ्करे दिनानां पते नमो नमो निशङ्कने इषते मदे तस्कराणां पते नमो नमो भट्टते परिवण्टते सायूनां पते नमो नमो निचेरवे परिचर्याणां दिशतां मुषतां पते नमो नमो शिवद्भक्तवो नक्तन्दरच्च प्रकुण्तनां पते नमो नमो विष्णेशने कृषयाय कुलुग्नानां पते नमो नमो यशोधन्वाने बेच्चवो तन्ने बेच्चवो वरदाने बेच्चवो नमः सद्दोज बेच्चवो नमः सद्दोज बेच्चवो रासिने बेच्चवो ने बेच्चवो नमः सद्दोजा ब्रच्चवो निष्ठोद बेच्चवो नमः सभापति बेच्चवो नमः अश्वेभ्यो शपति बेच्चवो नमः ओम नमो अव्याधिनेभ्यो अव्याधिने बेच्चवो नमो नमो अवकनागमपति बेच्चवो नमो नमो ऋष्ये बृहस्पति बेच्चवो नमो नमो व्रातेभ्यो व्रातपति बेच्चवो नमो नमो गणेभ्यो गणपति बेच्चवो नमो नमो विरूपेभ्यो विश्वरूप बेच्चवो महद्बच्चवरे बेच्चवो अर्थे प्रति बेच्चवो रतेभ्यो अर्थे बेच्चवो नमो सेना विट्टे सेनाच्चवो कित्तु संपदकादि बेच्चवो सतकार बेच्चवो नमो नमो कुलालेभ्यो कर्मारे बेच्चवो नमो नमो पुञ्जुष्टेषु निषादे बेच्चवो नमो नमो शिखद्वन्वाने बेच्चवो नमो नमो ऋगेभ्यां पनि बेच्चवो नमो अश्वेभ्यो शपति बेच्चवो नमः ओम नमो भवाय च रुद्राय च नमः शर्वाय च पशुपते च नमो नीलग्रीवाय च इति कण्ठाय च नमः कवर्तने च पुस्तके च नमः सहस्राक्षातनमने च नमो गिरीचा च विष्टा च नमः मीडुष्टमाय स्मदे च अस्वा च वामने च भरते च नमो वर्षे च वृद्धानमुदने च नमः क्रिया च प्रथमा शिरा च नमः शीघ्रा च शीघ्रा च ओम्या च वस्ना च कृत्या च दीप्या च ओम नमो ज्येष्ठाय च कनिष्ठाय च पुरयाचार्या च मध्यमा च प्रगल्या च रगन्या च बुद्ध्या च सौम्या च वर्या च नमो याम्या च क्षेमा च पूर्वा च कल्या च नमः श्लोका च वसन्या च वन्या च कक्षा च वाचा नमः शैन्या शूर्या च वर्मने च वर्तने च बिलिन्दने च गौतने च नमः श्रुतादेव्याय ओम नमो तन्दुव्या च वन्या च दुष्टमे च रोजा च दूताय व्रजा च नमो ऋषङ्गने शमदे च नमः स्तवे च आतने च नमः साध्वा धर्मने च नमः तुत्या च वत्या च नमः काट्या च नीप्या च नमः साध्या च आराध्या च नाद्या च भञ्जा च नमः कूप्या च वच्चा च वर्षा च वर्षा च मेघ्या च विदिता च नमः स्त्रिया च तप्या च वाप्या च रश्म्या च वास्तव्या च वातवजा च ओम नमः सोमाय च रुद्राय च स्थाम्या श्रुते च ज्ञा च प्रचुते च नमः उग्रा च भीमा च नमः अग्रे बुधाय च दूरे बुधाय च नमो अन्त्येन सुरक्षेभ्यो ऋकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोपवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय रुद्राय च नमः तीर्याय च